नमस्सर्वेभ्यः। अद्य परमलघुमञ्जूषायाम् 11 पाठः, मार्च् मासस्य 31 दिनाङ्कः। अद्य व्यञ्जनावृत्तेः निरूपणं ग्रन्थानुगुणं पश्यामः। आदौ मङ्गलम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। शिवन्नत्वा हि नागेशेनानिन्द्या परमालघुः वैयाकरणसिद्धान्तमञ्जूषैषा विरच्यते। वृत्तिः त्रिधा भवति, शक्तिः लक्षणा व्यञ्जना चेति दृष्टम्। तत्र वृत्तिः नाम पदपदार्थयोः सम्बन्धः। पदस्य यः प्रधानः अर्थः तस्य विषये शक्तिः एव वृत्तिः इत्युच्यते। वाच्यवाचकभावापरपर्याय परपदार्थयोः सम्बन्धः शक्तिः इति। So shakti represents the what to say, the actual meaning that a word conveys directly. The direct meaning which is expressed by a word is conveyed through shakti. तादृशः अर्थः शक्यः इत्युच्यते, पदञ्च शक्तम् इत्युच्यते। किन्तु कदाचित् पदस्य यः प्रसिद्धः अर्थः सः न सङ्गच्छते। प्रयोगे यदा दृश्यते, एकं पदं प्रयुज्यते, किन्तु तस्य प्रसिद्धः अर्थः न उपपद्यते। अनुपपत्तिः, अन्वय अनुपपत्तिः अथवा तात्पर्य अनुपपत्तिः यद्विवक्ष्यते तत् तात्पर्यं तेन न बोध्यते। एवम् अनुपपत्तौ सत्याम् अस्माभिः अपरः अर्थः आश्रीयते। सः अर्थः लक्ष्यार्थः इत्युच्यते। स च शक्यार्थेन सम्बद्धः अर्थः एव भवति। स्वशक्यसम्बन्धः लक्षणा इति लक्षणावृत्तेः स्वरूपं। शक्यार्थेन सह सम्बन्धः लक्षणा इत्युच्यते। तादृशसम्बन्धद्वारा यः अर्थः प्रतीयते सः लक्ष्यार्थः इत्युच्यते। तादृशं पदं लाक्षणिकं, वृत्तिश्च लक्षणा इत्युच्यते। मुख्यार्थबाधे सत्येव लक्षणायाः प्रवृत्तिः, किञ्च मुख्यार्थेन सम्बद्धस्यैव अर्थस्य भानं भवति लक्षणावृत्त्या। यथा गङ्गायां घोषः इत्युक्ते गङ्गापदस्य शक्यार्थः तीरं, किन्तु क्षम्यतां, गङ्गापदस्य शक्यार्थः प्रवाहः, किन्तु प्रवाहे घोषस्य सत्ता नोपपद्यते इत्यतः प्रवाहसम्बद्धं तीरं लक्ष्यार्थत्वेन स्वीक्रियते। अतः गङ्गापदस्य तीरे लक्षणा इत्युच्यते। तत्र तीरं लक्ष्यार्थः, गङ्गा इति पदं लाक्षणिकम्। इदानीं तृतीया एषा वृत्तिः व्यञ्जना इत्युच्यते। तत्र तार्किकाणां मते लक्षणयैव व्यञ्जना गतार्थ. So tarkikas cover lakshana, cover vyanjana under lakshana. So anything which is not the direct meaning, which is not shakti, will be conveyed by lakshana is what they hold, but we do not agree. अतः एव तत्र व्यञ्जना स्वरूप कथने एव लक्षणया वैशिष्ट्यं वैलक्षण्यं स्पष्टं प्रतिपाद्यते नागेशभट्टेन। ननु व्यञ्जना कः पदार्थः उच्यते? मुख्यार्थबाधनिरपेक्षबोधजनकः. So the first thing which distinguishes व्यञ्जना from lakshana is that मुख्यार्थबाधः अनपेक्षितः। पदस्य पदानां वा यः शक्यार्थः स तु अन्वेत्येव, तत्र नास्ति सन्देहः। व्यञ्जनावृत्तौ पदस्य शक्यार्थः शक्यार्थस्य बोधः भवति। तदतीत्यापि अन्यस्य कस्यचिदर्थस्य बोधः भवति, सः अर्थः व्यङ्ग्यार्थः। अत्र शक्यार्थस्य बाधः नास्ति, शक्यार्थोऽपि युज्यते, किन्तु न तावता तात्पर्यसिद्धिः। So the shakyartha fits, it is perfectly fine, but the communication does not stop there. Okay.
So it is not just that, there is something which is to be conveyed beyond the meaning of the word. So an implication which is called as the Vyangyartha, and vritti is called Vyanjana. Mukhyartha badha nirapeksha bodha janakah, Mukhyartha sambandha asambandha sadharanaha. Etad dvitiyam vailakshanyam lakshanayaha. Lakshana sarvada mukhyartha sambandha eva. स्वशक्यार्थ संबंधः स्वशक्य संबंधः लक्षण इत्युच्यते. अत्र तु मुख्यार्थेन सह संबंधः कदाचित् भवितुमर्हति, कदाचित् न भवत्यपि. अतः संबंध असंबंध साधारणः. प्रसिद्ध अप्रसिद्धार्थ विषयकः. किंच व्यंजनया यः अर्थः भासते सः प्रसिद्धः स्यात्. प्रसिद्धः नाम सर्वैः बोद्धुं शक्यः, अथवा अप्रसिद्धः नाम कैश्चिदेव बोद्धुं शक्यः. As we see that Vyanjana is very subjective. It is based many times on the relation between the Shrota and the Vakta. Okay, how they know each other and what is the previous samskara between them. Ataha prasiddha prasiddhartha vishayakah vaktradi vaishishtajnana pratibhadyudbuddhah. Tatra Vyanjanayam kim karanam bhavati vaktradi vaishishtyajnanam. कः वक्ता एकमेव वाक्यं भिन्नैः यदि उच्यते तर्हि तत्र भिन्नः अर्थः भासते. अतः वक्त्रादि वैशिष्ट्य ज्ञानं न केवलं वक्तुः अन्येषामपि अस्ति, अग्रे उच्यते. तेषां वैशिष्ट्यस्य ज्ञानं किञ्च प्रतिभा. श्रोतुः प्रतिभा अपि अपेक्ष्यते व्यङ्ग्यार्थस्य अवगमने. वक्ता कदाचित् वदेत्, किन्तु तेन किम् उद्दिष्टं, तस्य किं कुत्र तात्पर्यम् इति ज्ञाने श्रोतुः प्रतिभा अपि अपेक्ष्यते. एवञ्च वक्त्रादि वैशिष्ट्य ज्ञान प्रतिभादि उद्बुद्धः संस्कारविशेषः व्यञ्जना. अतएव निपातानां द्योतकत्वं स्फोटस्य व्यङ्ग्यता च हर्यादिभिरुक्ता. व्यञ्जनावृत्तिः वैयाकरणैः बहुत्र अङ्गीक्रियते. न केवलं सामान्य व्यवहारे, व्याकरणशास्त्रे अपि व्यङ्ग्यार्थस्य उपयोगः बहुधा भवति. निपातानां द्योतकत्वं. निपाताः द्योतकाः उत वाचकाः इति महती चर्चा प्रवर्तते व्याकरणे. निपाताः नाम प्राग्रीश्वरान् निपाताः इति सूत्रेण निपाताधिकारः विधीयते. तत्र बहवः सन्ति. चादयः असत्त्वे, प्रादयः इत्यादि रूपेण बहूनां शब्दानां निपातसंज्ञा विधीयते. एतेषां निपातानां कोऽर्थः इति प्रश्नः. यथा उपसर्गाः, उपसर्गाः अपि निपाताः. इदानीं तेषां स्वीयः अर्थः अस्ति वा इति प्रश्नः. यथा प्र इति कश्चित् उपसर्गः अस्ति, सः भिन्नेभ्यः धातुभ्यः प्र इति उपसर्गस्य सम्बन्धः भवितुमर्हति भिन्नैः धातुभिः सह. तथा सति तस्य कः अर्थः इति प्रश्नः. सः कमपि अर्थं स्वयं बोधयति वा इति चेत् नास्ति स्वीयः अर्थः. तर्हि किं करोति? निपाताः द्योतकाः. किं नाम द्योतकत्वम्? अत्र उच्यते निपातानाम् इति तेषां मुख्यार्थ अभावेन लक्षणया असंभवात् व्यञ्जकता रूपा द्योतकतैव इत्यर्थः. So there was somewhere else where he says what is द्योतका, अथवा मूले एव अस्ति. द्योतकत्वं च स्वसमभिव्याहृत पदनिष्ठ शक्ति व्यञ्जकत्वम्. किं नाम द्योतकत्वम् इति चेत् स्वसमभिव्याहृत पदं, स्वसमभिव्याहृतं यत् पदं. यथा गम इति धातुरस्ति, तस्य अनु इति उपसर्गः योज्यते, अनुगच्छति इति रूपं. तत्र स्वं नाम अनु इति निपातः, स्वसमभिव्याहृतं पदं नाम गम इति धातुः. तस्मिन् धातौ तत्पदनिष्ठ शक्तिः, तस्य धातोरेव, गम इति धातोरेव बहवः अर्थाः सन्ति. गच्छति इत्यस्य सामान्यः यः अर्थः, अनुगच्छति इत्यस्य यः अर्थः, टु गो, टु फॉलो, टु कम बैक. आगच्छति इत्युक्ते टु कम बैक. एवं यः भिन्नः अर्थः अस्ति स सर्वोऽपि अर्थः धातोरेव इति सिद्धान्तः. धातवः बह्वर्थवाचकाः. So all the meanings which are
which we understand with the help of upasargas are actually the meanings of the dhatu. Dhatoreva teshu sarveshu artheshu shaktihi. Kintu upasargasya yojaneन सा शक्तिः व्यज्यते. स्वसमभिव्याहृत पदनिष्ठ शक्ति व्यंजकत्वं तां शक्तिं व्यंजयन्ति उपसर्गाः. अतः उपसर्गाणां स्वीयः अर्थः नास्ति. द्योतकत्वं, द्योतकत्वं नाम स्वसमभिव्याहृतः यः धातुः तस्य अर्थविशेषं बोधयन्ति एते उपसर्गाः. अतः अत्रापि व्यञ्जनावृत्तिः अङ्गीक्रियते. So they do not they convey something more than what is the actual meaning or the prasiddha artha of the dhatu. So that is through the vyanjana. Atayeva nipatanam dyotakatvam sphotasya vyangyata cha. Sphota vishaye api agre pashyamah. Sphotaha katham artham abhidadhati abhidadhati ityatra vyanjana vrittihi eva angikriyate न तु शक्तिः साक्षात्. अतः अतएव निपातानां द्योतकत्वं स्फोटस्य व्यङ्ग्यता च हर्यादिभिः, हरिः इत्यनेन भर्तृहरिः वाक्यपदीयकारः तदादिभिः उक्ता. द्योतकत्वं च स्वसमभिव्याहृत पदनिष्ठशक्तिव्यञ्जकत्वम् इति. वैयाकरणानामपि एतत् स्वीकारः आवश्यकः. अतः वैयाकरणमते व्यञ्जनावृत्तिः अवश्यं स्वीकरणीया एव. एषा च शब्द तदर्थ पद पदैकदेश वर्णरचना चेष्टादिषु सर्वत्र तथैव अनुभवात्. अपि च एतत् स्मर्तव्यं व्यञ्जना इति वृत्तिः शक्तिः पदे, कदाचित् वाक्ये इत्युच्यते किन्तु पदे शक्तिः, पदस्य अवयवानां वा शक्तिः भवति. लक्षणावृत्तिः पदे एव स्वीक्रियते न तु अवयवेषु, कदाचित् वाक्ये स्वीक्रियते. किन्तु व्यञ्जनावृत्तिः इट इज मच मोर व्यापक, मच वाइडर देन इट. शब्दः तदर्थः पदं पदस्य एकदेशः नाम भागः अथवा अवयवः, वर्णरचना कदाचित् वर्णानां रचनया कः वर्णः उपयुज्यते इत्यनेनापि कश्चित् व्यङ्ग्यार्थः भाति. चेष्टादिषु and body language, which is very important as a communication. Okay, so all that comes under vyanjana. या किञ्चित् उच्यते तत्र मम मुखभावं वीक्ष्य एव कश्चन अर्थः व्यङ्ग्यार्थः प्रतीयते. कदाचित् मम ध्वनौ यः विशेषः तेन व्यङ्ग्यार्थः प्रतीयते. कदाचित् विशिष्टं पदं किञ्चित् उपयुज्यते तेन व्यङ्ग्यार्थः प्रतीयते. कदाचित् विशिष्टाः वर्णाः उपयुज्यन्ते, यथा काव्येषु बहुधा उपयुज्यते, यत्र वीररसस्य अथवा धैर्यस्य प्रतिपादनं कर्तव्यं तत्र कर्कशव्यञ्जनानि उपयुज्यन्ते. यत्र तु शृङ्गारादयः भावाः व्यञ्जनीयाः तत्र तु मृदुवर्णानाम् उपयोगः क्रियते. एवं वर्णरचनायामपि व्यञ्जना विद्यते. एषा च शब्द तदर्थ पद पदैकदेश वर्णरचना चेष्टादिषु सर्वत्र तथैव अनुभवात्. यतोहि व्यञ्जना अनुभवमात्रवेद्य. So व्यञ्जना cannot be defined. It is something which is purely subjective. अत्र व्याख्याने पश्यन्तु, लक्षणा पदनिष्ठा व्यञ्जना तु एकदेशनिष्ठा अपि इत्यर्थः. लक्षणा तु पदे एव स्वीक्रियते, यथा गंगा इति पदे तत्र प्रकृतिभागे वा प्रत्ययभागे वा लक्षणा न स्वीक्रियते. व्यञ्जना तु कदाचित् एकदेशनिष्ठा अपि भवितुमर्हति. तथैव अनुभवात्. वक्त्रादिवैशिष्ट्यज्ञानं च व्यङ्ग्यविशेषबोधे सहकारी इति न सर्वत्र तदपेक्षा इति अन्यत्र विस्तरः. एतदपि अस्ति. वक्त्रादिवैशिष्ट्यज्ञानं, कः वक्ता कः श्रोता इत्यादि ज्ञानं व्यङ्ग्यविशेषबोधे सहकारी, सहकरोति. इट् डस् असिस्ट इन् evoking the व्यङ्ग्यार्थ. न सर्वत्र तदपेक्षा, किन्तु सर्वत्र वक्तृज्ञाने सत्येव व्यङ्ग्यार्थस्य भानं भवति इति नास्ति. कदाचित् तद् भवति, किन्तु वक्तुः ज्ञानं विना अपि वाक्येन अपि व्यङ्ग्यार्थः बोद्धुं शक्यः. न सर्वत्र तदपेक्षा इति अन्यत्र विस्तरः. अन्यत्र नाम मञ्जूषायां
वैयाकरणसिद्धान्तमञ्जूषायां व्यञ्जनायाः विषये अधिकम् उच्यते नागेशभट्टेन। अत्र तु नोच्यते, सामान्यस्वरूपमेव उक्त्वा विरमति। वक्त्रादिवैशिष्ट्यज्ञानम् इत्यस्ति, तत्र वक्त्रादयश्च, वक्त्रादि आदि नाम किम् इत्युक्ते वक्तृ बोद्धव्य काकु वाक्य वाच्य अन्यसन्निधि देश काल प्रस्ताव चेष्टादयः। पुनः तत्रापि आदिपदमस्ति एतत् सर्वमपि। सो देयर आर सेवरल फैक्टर्स व्हिच इन्फ्लुएंस द व्यङ्ग्यार्थ। यथा वक्तृ, हू स्पीक्स, बोद्धव्यः, कः बोद्धव्यः, हू इज द इंटेंडेड listener, or to whom is the information intended to be conveyed. Bodhavyah kaha. Kaku, kaku is a special, it is, it's a question which is inherent in a statement. Vakya, the sentence itself. Vachya, the vachyarthaha kaha. Anya sannidhihi, anyasya purushasya anyesham sannidhihi. So the speaking or the way of expression may be different in presence of other people or in presence of specific people if you are referring obliquely to them. Deshaha, kutra uchyate, kalaha, prastavaha, cheshtadayah. Prastavaha nama prakaranam. Cheshtadayah, cheshta ityanena daihika, sharirika or movements, the body language. Etat sarvamapi vyangyarthasya bhane sahakari bhavati. So all of them help in evoking the vyangyartha, which is very specific. Kintu etad vina api kevalad vakyadapi kadachit vyangyarthasya pratitihi bhavati. एषा च व्यञ्जना यथा मया उक्तं तत्र व्यञ्जनायाः उदाहरणं न दीयते नागेशभट्टेन। अत्र व्याख्याने उदाहरणद्वयमस्ति। ज्ञानार्थं पश्यामः। व्यञ्जना द्विविधा इत्युच्यते, शब्दशक्तिमूला तथा अर्थशक्तिमूला इति। अत्र अस्ति शब्दशक्तिमूला व्यञ्जना एवं अर्थशक्तिमूला व्यञ्जना इति। यत्र विशिष्टस्य शब्दस्य प्रयोगेण व्यङ्ग्यार्थस्य प्रतीतिः भवति सा शब्दशक्तिमूला व्यञ्जना इत्युच्यते। यथा दूरस्था भूधरा रम्याः इति प्रयोगः। दूरस्थाः भूधराः, भूधरः नाम भुवं धरति इति पर्वतः। दूरस्थाः पर्वताः रम्याः इति सामान्योक्तिः। तत्र दूरस्थाः भूधराः रम्याः इति प्रयुज्यते केनचित्। दूरे पर्वताः दूरादेव अत्यन्तं रमणीयाः, न तु समीपेन इति सः श्लोकः अपि अस्ति। दूरतः पर्वतो रम्यः बन्धुरम्यः परस्परं युद्धस्य च कथा रम्या त्रीणि रम्याणि दूरतः इत्युच्यते। दूरतः पर्वतः रम्यः, दूरात् द्रष्टुं रम्यः भवति, किन्तु समीपं गच्छामः चेत् शिलाकण्टकादिकं ज्ञायते। बन्धुरम्यः परस्परं, बन्धुः परस्परं दूरतः एव रम्यः। दूरे सन्ति तर्हि सर्वं कुशलं वा इति कुशलवार्तया सर्वं यत्र सम्पद्यते तत्र सम्यक्, किन्तु बहु नैकट्यं यदा प्राप्यते तदा परस्परं दोषाः अवगम्यन्ते। युद्धस्य च कथा रम्या, युद्धस्य कथा श्रोतुम् अत्यन्तं रम्या भवति, रोमाञ्चकं भवति सर्वं, किन्तु वस्तुतः युद्धं भयानकमेव। त्रीणि रम्याणि दूरतः इति प्रसिद्धः श्लोकः। अत्रापि दूरस्थाः पर्वताः रम्याः इति, किन्तु पर्वतशब्दस्य स्थाने भूधरः इति विशिष्टः शब्दः उपयुक्तः। तेन किं ज्ञायते? पर्वतानामिव राज्ञामपि भुवं धरति इत्यनेन यथा पर्वतः तथा राज्ञः अपि प्रतीतिः भवति। अर्थात् राजभ्यः दूरे एव स्थातव्यं, बहु नैकट्यं मास्तु इति अर्थः व्यज्यते। अत्र वस्तुतः शक्तिः अर्थः पर्वताः, दूरस्थाः पर्वताः इत्येव, किन्तु विशिष्य भूधर इति शब्दस्य प्रयोगेण राज्ञाम् अपि प्रतीतिः भवति। अतः तत्र and also so that particular भूधराः इति शब्देन यत्र राज्ञः
भानं भवति व्यङ्ग्यार्थेन तत्र देशकालादिकम् अपि उपकुर्यात्. So it also depends on where it is told and to whom and all. As we saw, all those factors are there, but still the vyangyartha here is because of the specific use of the word bhudhara. यदि दूरस्थाः पर्वतारम्याः इत्युच्यते तत्र राज्ञः व्यङ्ग्यत्वं न स्यात्. अतः एतादृशी शब्दशक्ति मूला व्यंजना इत्युच्यते. So the word here is through the व्यंजना here is through the use of a specific word. Okay. अन्या अर्थशक्ति मूला. किम् उदाहरणम्? अत्र अस्ति एकम् उदाहरणं. गच्छ गच्छसि चेत् कान्त पन्थानः सन्तु ते शिवाः ममापि जन्म तत्रैव भूयाद् यत्र गतो भवान्. काचित् कान्ता पतिं वदति. पतिः प्रवासार्थं प्रस्थितः. गच्छ गच्छसि चेत् कान्त कान्त गच्छसि चेत् गच्छ. ते पन्थानः शिवाः सन्तु मार्गः सुखकरः भवतु. ममापि जन्म तत्रैव भूयात् यत्र गतो भवान्. यस्मिन् देशे भवान् गच्छति तत्रैव ममापि जन्म भवतु इति श्लोकः. श्लोकस्य वाच्यार्थः. वाच्यार्थस्य बाधः कोऽपि नास्ति. वाच्यार्थः सर्वं सङ्गच्छते. किन्तु अत्र किं व्यज्यते? What is the vyangyartha here? What is the implication here? किं व्यज्यते? कः व्यङ्ग्यार्थः? Namaste. I think she's stating that she's going to die. Exactly. So that too, it is very clear, the implication. Because tatraiva bhuyad yatra bhavan gatah. Bhavan yasmin yam desham gacchati tatraiva mama janma. Janma tu marananantarameva punarjanma bhavitum arhati kila. Atah bhavan gacchati ched aham riye ityarthah vyajyate. Na tu sakshad uchyate. She is not stating that she will die. But saha vyangyarthah अर्थशक्ति मूला व्यंजना. अत्र अर्थस्य ज्ञानेन अत्र विशिष्य केनचित् शब्देन सह अर्थः प्रतीयते इति न, पूर्णस्य वाक्यस्य अर्थावगमनेन व्यङ्ग्यार्थस्य प्रतीतिः अस्ति. एतादृशी व्यंजना अर्थशक्तिमूला व्यंजना इत्युच्यते. एवं शब्दशक्तिमूला अर्थशक्तिमूला इति व्यंजना द्विविधा. अलङ्कारशास्त्रे तु अन्यथापि विभागादिकं भवत्येव. As I said, the dhvani siddhanta, it is, I mean, much well developed. So it is based on vyanjana. अत्र तु अस्माभिः एतावता अलम् अस्माकम्. एवं व्यंजना इति काचित् वृत्तिः. यत्तु तार्किकाः लक्षणयैव गतार्था व्यंजना इति न सा स्वीकार्या इत्याहुः. तार्किकाः किं वदन्ति? लक्षणया एव व्यंजना गतार्था. अर्थात् व्यंजनावृत्त्या ये अर्थाः साधनीयाः ते सर्वे लक्षणया एव साधयितुं शक्याः. अतः व्यंजनावृत्तिः न स्वीकार्या इत्याहुः. व्यंजना इति पृथक् वृत्तेः आवश्यकता नास्ति इति वदन्ति. तन् न. तार्किकाणां व्यंजना निराकरणं न युज्यते. किमर्थं? लक्षणायाः मुख्यार्थ बाधपूर्वक लक्ष्यार्थ बोधकत्वात्. लक्षणया किं भवति? मुख्यार्थस्य बाधे सति लक्ष्यार्थस्य बोधः भवति. यथा गंगापदे प्रवाहरूपस्य अर्थस्य बाधे सति तीरम् इत्यर्थस्य प्रतीतिः भवति. एवं मञ्चाः क्रोशन्ति इत्युक्ते मञ्चरूपस्य शक्यार्थस्य क्रोशन असंभवात् मुख्यार्थस्य बाधे सति मञ्चस्थिताः पुरुषाः इति लक्ष्यार्थस्य भानं भवति. सर्वत्र मुख्यार्थबाधे सत्येव लक्षणा. बाधः नाम तदेव अनुपपत्तिः. तात्पर्य अनुपपत्तिरेव लक्षणा बीजम् इति. अत्र तु नास्ति मुख्यार्थस्य बाधः. दूरस्थाः भूधराः रम्याः इत्युक्ते दूरस्थाः पर्वताः रम्याः इति सत्यमेव. तत्र नास्ति बाधः. एवमेव
गतोस्तमर्कः इति प्रयुक्ते सूर्यः अस्तङ्गतः इति मुख्यार्थः उपपन्न एव सत्यमेव that is true and that is relevant किन्तु न तावता व्यङ्ग्यार्थस्य भानं मुख्यार्थस्य बाधः नास्ति इत्यतः लक्षणया गतार्थत्वं न भवति लक्षणायाः मुख्यार्थबाधपूर्वक लक्ष्यार्थबोधकत्वात् मुख्यार्थसम्बद्धार्थस्यैव लक्षणया बोधकत्वात् अपि च मुख्यार्थेन सम्बद्धः यः अर्थः स एव लक्षणया बुध्यते अस्माभिः दृष्टं पञ्चविधाः सम्बन्धाः भवन्ति तात्स्थ्यात् तथैव ताद्धर्म्यात् तत्सामीप्यात् तथैव च तत्साहचर्यात् तादर्थ्यात् ज्ञेया वै लक्षणाबुधैः एतादृशाः सम्बन्धाः सन्ति मुख्यार्थसम्बद्धार्थस्यैव लक्षणाया बोधकत्वात् व्यञ्जनायाः अतथात्वेन व्यञ्जना तु न तथा मुख्यार्थस्य बाधः नापेक्ष्यते तत्सम्बद्धः अर्थः एव बोधनीयः इत्यपि नास्ति यथा गतोस्तमर्कः इति श्रुते कश्चित् चौरः स्वस्य चौरकर्मणः कालः सम्पन्नः इति यदि चिन्तयति तर्हि तत्र सूर्यास्तस्य तस्य च साक्षात् सम्बन्धः नास्ति एवं कश्चित् सन्ध्यावन्दनं करणीयम् इति चिन्तयति चेत् साक्षात् सम्बन्धस्तु नास्ति मुख्यार्थस्य व्यङ्ग्यार्थस्य च कदाचित् सम्बन्धः भवितुमर्हति किन्तु तन्न अपेक्षते व्यञ्जन लक्षणायां तु सम्बन्धः भवेदेव इति नियमः अस्ति व्यञ्जनायाः अतथात्वेन नाम मुख्यार्थबाधपूर्वक अर्थबोधकत्वं नास्ति मुख्यार्थसम्बद्धस्यैव अर्थस्य बोधः इत्यपि नास्ति अतः तदनन्तर्भावाच्च इति दिक् अतः व्यञ्जना लक्षणायां नान्तर्भवति सा पृथग्वृत्तित्वेन अङ्गीकार्या एव इति व्यञ्जना विचारः so that is all Nagesha has to say about Vyanjana in the Paramalaghu Manjusha. Okay, so there is much more to Vyanjana. Vyanjana is much wider and much more abstract than Shakti and Lakshana, but we only got a general idea of Vyanjana. Any questions? अग्रिमं प्रकरणमस्ति परमलघुमञ्जूषायां स्फोटनिरूपणम् आदौ एव स्फोटेनैव आरब्धः ग्रन्थः अष्टधा स्फोटः इति स्फोटः त्रिधा पदवाक्य वर्णपदवाक्यस्फोटेन वर्णपदवाक्यभेदेन त्रिधा पुनश्च तत्र जातिव्यक्तिभेदेन षोडा अखण्डपदस्फोटः अखण्डवाक्यस्फोटः इति अष्टौ स्फोटाः इत्युक्तम् ततश्च शब्दप्रामाण्यं साधयित्वा शब्दस्य अर्थस्य च विद्यमानाः त्रयः सम्बन्धाः नाम वृत्तयः परीक्षिताः शक्तिः लक्षणा व्यञ्जना चेति तिस्रः वृत्तयः एते वृत्तयः एतासां वृत्तीनाम् आश्रयः भवति शब्दः नाम शब्दस्य अर्थस्य च सम्बन्धः वृत्तिः अतः शब्दाश्रयाः इमाः वृत्तयः तर्हि तः शब्दः कः सो वाट् इस् दट् शब्द ननु कोऽयं वृत्त्याश्रयः शब्दः वृत्त्याश्रयः शब्दः कः सो वाट् एक्साक्ट्ली डू वी मीन् बै द शब्द शब्दस्वरूपं किम् इति इदानीं विचार्यते वर्णाः प्रत्येकम् इति चेत् न प्रत्येकं वर्णः अस्माभिः उच्चार्यते सः प्रत्येकोऽपि वर्णः एव शब्दः इति चेत् न सम्भवति अर्थात् वर्णानां वाचकत्वं न वर्णस्य पृथक् वर्णस्य शक्तिः लक्षणा व्यञ्जना वा न सम्भवति किमर्थं द्वितीयादिवर्णोच्चारणवैयर्थ्यापत्तेः यदि वर्णेनैव कश्चित् अर्थः बुध्यते तर्हि मया
रामः इति वक्तव्यं तत्र रेफोच्चारणे रेफस्य उच्चारणेनैव यदि अर्थबोधः भवति तर्हि द्वितीयादिवर्णोच्चारणवैयर्थ्यापत्तेः द्वितीयवर्णादारभ्य इतरेषां वर्णानां बोधः व्यर्थः वर्णानाम् उच्चारणं व्यर्थं द्वितीयादिवर्णोच्चारणवैयर्थ्यापत्तेः यदि प्रथम वर्णादेव अर्थबोधः भवति तर्हि द्वितीयादिवर्णाः किमर्थम् उच्चारणीयाः अतः वर्णः प्रत्येकम् अर्थं बोधयति इति न केवलस्य रेफस्य उच्चारणेन न कश्चित् अर्थः बुध्यते अस्तु तर्हि वर्णसङ्घातः इति वदामः वर्णसङ्घातः नाम समूहः वर्णसमूहः शब्दः इति चेत् तदपि नापि वर्णसङ्घातः किमर्थम् उच्चरितप्रध्वंसित्वेन यौगपद्य असम्भवात् समूहः कदा भवति बहवः अवयवाः एकस्मिन् देशे एकस्मिन् काले सन्ति चेत् सः समूहः इत्युच्यते यथा एकं स्थलम् एतं प्रकोष्ठं प्रति एकैकशः 5 जनाः प्रथमः आगच्छति गच्छति द्वितीयः आगच्छति गच्छति तृतीयः आगच्छति गच्छति एवं चेत् अत्र जनसमूहः इति वक्तुं शक्यते वा न शक्यते अथवा अहम् अत्र अस्मि अन्यः पार्श्वगृहे अस्ति अपरः कश्चित् ततोप्यन्यगृहे अस्ति तदा वा जनसमूहः इति वक्तुं शक्यते वा न शक्यते कदा समूहः इत्युच्यते एकस्मिन् देशे एकस्मिन् काले बहूनाम् अवयवानां सत्त्वे समूहः इत्युच्यते किन्तु वर्णानां युगपत् स्थानं नास्ति नापि वर्णसङ्घातः उच्चरितप्रध्वंसित्वेन वर्णः यदा उच्चार्यते तदा अग्रिमक्षणे एव ध्वंसः अपि भवति वर्णाः न तिष्ठन्ति say they are not as soon as you utter them they are lost before you utter the second letter the first letter is gone उच्चरित प्रध्वंसि उच्चारण समनन्तरमेव प्रध्वंसः भवति वर्णानां तथा सति यौगपद्य असम्भवात् युगपद् नाम एकस्मिन् काले बहूनां वर्णानां सत्वं नास्ति न सम्भवति यदा द्वितीयवर्णः उच्चार्यते तदा प्रथमवर्णः नष्टः तृतीयस्य उच्चारणकाले प्रथमः द्वितीयः इति उभावपि नष्टौ अतः उच्चरितप्रध्वंसित्वेन यौगपद्य असम्भवात् अतः वर्णसङ्घातः शब्दः वर्णसङ्घातः अर्थस्य वाचकः इत्यपि वक्तुं न शक्यते वर्णानां सङ्घातः एव न सम्भवति सर्वे वर्णाः पृथक् पृथक् उत्पद्यन्ते नश्यन्ति इत्येव क्रमः अभिव्यक्तेः उत्पत्तेः वा क्षणस्थायित्वात् तत्रापि द्वेधा वदति वर्णाः नित्याः इति केषाञ्चन मतं यथा वैयाकरणमते वर्णाः नित्याः नाम वर्णस्य उत्पत्तिः इति किमपि नास्ति वर्णाः सर्वदा सन्ति तेषाम् अभिव्यक्तिः उच्चारणद्वारा दे आर् जस्ट् एक्स्प्रेस्ड् सो दे आर् आल्वेस् प्रेजेंट तेषाम् अभिव्यक्तिः भवति इति केषाञ्चित् मतम् अन्येषां दर्शनानाम् अनुसारं वर्णाः अनित्याः नाम उत्पद्यन्ते विनश्यन्ति इत्यपि अस्ति यथा वा भवतु अभिव्यक्तेः उत्पत्तेर्वा अभिव्यक्तिः इति वा स्वीक्रियताम् उत्पत्तिः इति वा स्वीक्रियताम् क्षणस्थायित्वात् क्षणं नाम अत्यल्पः कालः इट इज नॉट इवन अ सेकेंड इट इज सेवरल some much smaller this than a second okay अभिव्यक्तेः उत्पत्तेर्वा क्षणस्थायित्वात् क्षणात्मककालस्य प्रत्यक्ष अयोग्यत्वेन क्षणात्मकः कालः अत्यन्तं लघुः कालः तादृशः कालः प्रत्यक्षः न भवति so that is a kshana is a kala which is not perceptible it's a very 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 short duration of time which cannot be perceived at all अभिव्यक्तेः उत्पत्तेर्वा क्षणस्थायित्वात् क्षणात्मककालस्य प्रत्यक्ष अयोग्यत्वेन तदवच्छिन्नस्य वर्णस्यापि अप्रत्यक्षत्वात् अतः क्षणकालेन अवच्छिन्नः यो वर्णः सोऽप्येवं प्रत्यक्षः भवितुं नार्हति अतः वर्णसङ्घातः इत्यपि वक्तुं न शक्यते उच्चारण अधिकरण कालोत्तरकालवृत्ति ध्वंस प्रतियोगित्वम् उच्चरित प्रध्वंसित्वम्
उच्चरितप्रध्वंसित्वं नाम किम्? उच्चारण अधिकरणकालः। उच्चारणं यस्मिन् काले भवति सः कालः उच्चारणाधिकरणकालः। तदुत्तरकालवृत्ति, तदुत्तरकाले यस्मिन् काले उच्चार्यते तदुत्तरकाले ध्वंसः अस्ति। तादृशस्य ध्वंसस्य प्रतियोगित्वं नाम अस्मिन् क्षणे यदि उत्पद्यते वर्णः अथवा अभिव्यज्यते तदुत्तरक्षणे तु ध्वंसः एव, क्षणद्वयमपि न तिष्ठति इत्यर्थः। एकस्मिन् क्षणे उत्पत्तिः अभिव्यक्तिर्वा भवति तदुत्तरकाले तु ध्वंस एव। उच्चारण अधिकरणकालः यः तदुत्तरकालवृत्ति वृत्तिः यः ध्वंसः नाम नाशः, तत् प्रतियोगित्वं, नाशस्य प्रतियोगी तु स एव। नाशः नाम अभावः, अभावस्य प्रतियोगी सः वर्णः। तादृशं प्रतियोगित्वम् उच्चरितप्रध्वंसित्वम्। अतः क्षणम् एकस्मिन् क्षणे उत्पद्यते, अपरस्मिन् क्षणे तु विनाशे एव। तथा सति तादृशानां वर्णानां यौगपद्यं न सम्भवति, प्रत्यक्षत्वमपि न सम्भवति। तथा सति वर्णसङ्घातः शब्दः अथवा वाचकः इति वक्तुं न शक्यते। इको एणचि इत्यादौ किञ्च एवम् अङ्गीकृते, अर्थात् ये वर्णाः उच्चरिताः प्रध्वंसिताः प्रध्वस्ताः तेषामेव वाचकत्वम् इत्यादि यदि अङ्गीक्रियते, इको एणचि इत्यादौ तस्मिन् इति परिभाषोपस्कृतवाक्यार्थे अयं पूर्वः अयं परः इति नष्टस्य प्रत्यक्षविषय इदं शब्देन पौर्वापर्यव्यवहार अयोगात्। इको एणचि इति सूत्रमस्ति। इकः अचिपरे यण् इति। तत्र अचि इति सप्तमी विभक्तिः श्रूयते। तस्याः कोऽर्थः इति चेत् तस्मिन् इति निर्दिष्टे पूर्वस्य अज् अव्यवहितपूर्वस्य इकः इत्यर्थः प्रतीयते। तत्र इको एणचि इत्यादौ तस्मिन् इति परिभाषोपस्कृतवाक्यार्थे, तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषया सह कृतः वाक्यार्थः नाम अजव्यवहित पूर्ववर्तिनः इकः यणादेशः भवति इति अर्थः। तत्र अयं पूर्वः अयं परः नाम सुधी उपास्यः इति चेत् तत्र उकारः परः ईकारः पूर्वः इत्येवम् अयं परः इति नष्टस्य प्रत्यक्षविषय इदं शब्देन। वस्तुतः यदा उच्यते सुधी उपास्यः उक्ते ईकारोऽपि नष्टः उकारोऽपि नष्ट एव, तथा सति नष्टस्य यः नष्टः वर्णः तस्य प्रत्यक्षविषय इदं शब्देन अयं पूर्वः अयं परः इति इदं शब्देन निर्देशः क्रियते। इदमः प्रत्यक्षनिर्देशे एव प्रयोगः इति नियमः अस्ति। इदमः प्रत्यक्षनिर्देशे, यत्र प्रत्यक्षस्य कस्य प्रत्यक्षं यः यद्वस्तु अस्ति तस्य निर्देशे एव इदं शब्दः उपयुज्यते। वर्णाः तु नष्टाः, तथा सति अयं पूर्वः अयं परः इति निर्देशः न युज्यते। प्रत्यक्षविषयक इदं शब्देन पौर्वापर्यव्यवहार अयोगाच्च। एवं यदि वर्णाः प्रत्येकं शब्दः नाम वाचकाः इति स्वीकृते दोषः द्वितीयादिवर्णोच्चारणस्य वैयर्थ्यं। प्रथमवर्णादेव यदि बोधः भवति तर्हि द्वितीयादिवर्णाः नोच्चारणीयाः इति। वर्णसङ्घातः शब्दः अथवा वर्णसङ्घातस्य वाचकत्वं यदि अङ्गीक्रियते तत्रापि क्लेशः, यतोहि वर्णानां सङ्घातः एव न सम्भवति, किञ्च ते वर्णाः अप्रत्यक्षाः। अपि च एवं स्वीकृते अयं पूर्वः अयं परः इत्यादि पौर्वापर्यव्यवहारः अपि न युज्यते। अतः एतदपि स्वीकर्तुं न शक्यते इति वदति। अग्रे इतोपि स्फुटविचारः अस्ति, अग्रिमवर्गे पश्यामः. We'll stop here today because I'm stopping a bit early because I need to go elsewhere. अग्रिमवर्गे स्फोटविचारम् अनुवर्तयामः. Any questions so far?
अद्य दृष्टस्य संक्षेपः व्यञ्जनावृत्तेः निरूपणम् अस्माभिः अधीतं। वक्त्रादिवैशिष्ट्यज्ञानप्रतिभादि उद्बुद्धः संस्कारविशेषः व्यञ्जना इत्येव व्यञ्जनायाः वस्तुतः स्वरूपम्। व्यञ्जना नाम संस्कारविशेषः। प्रतिभादि उद्बुद्धः प्रतिभावशात् वक्त्रादिवैशिष्ट्यज्ञानेन च सः संस्कारः उद्बुद्धः भवति इत्यर्थः। तत्र मुख्यार्थबाध निरपेक्षबोधजनकत्वम् अस्ति व्यञ्जनायाम्। मुख्यार्थबाधं विना अपि अन्यस्य अर्थस्य भानं यत्र भवति, मुख्यार्थेन सह अन्यस्य कस्यचित् अर्थस्य भानं भवति, सा व्यञ्जनावृत्तिः। मुख्यार्थ सम्बन्ध असम्बन्ध साधारणम्। सः अन्यः अर्थः यः भासते सः कदाचित् मुख्यार्थेन सम्बद्धः भवितुमर्हति, कदाचित् असम्बद्धः। प्रसिद्ध अप्रसिद्धार्थविषयकम्। किञ्च यः अर्थः भासते सः प्रसिद्धः नाम सर्ववेद्यः अपि भवितुमर्हति, कदाचित् तु न भवितुमर्हति। केवलं यः शृणोति अथवा यः वदति तयोरेव तस्य अर्थस्य भानं स्यात् विशिष्टसङ्केतादिवशेन। यथा तत्र उदाहरणानि दीयन्ते। कश्चित् सङ्केतः यथा प्रेमिणोः परस्परं यदि सङ्केतः अस्ति तर्हि सः व्यङ्ग्यार्थः किञ्चित् वाक्यं प्रयुज्यते, तस्य कः व्यङ्ग्यार्थः इति ताभ्यामेव ज्ञायते, अन्यैः न ज्ञायते. It's like, talking in codes or talking in secret words. You decide beforehand what means what or what implies what. Okay, so others will not be able to know it. अतः प्रसिद्ध अप्रसिद्धार्थ विषयकं भवति व्यञ्जनावृत्तिः। अतएव व्याकरणे बहुत्र व्यञ्जनावृत्तेः अङ्गीकारः अस्ति। द्योतकं निपातानां द्योतकत्वं नाम स्वसमभिव्याहृतपदनिष्ठशक्तिव्यञ्जकत्वं। शक्तिं व्यञ्जयन्ति निपाताः। शक्तिः कुत्र अस्ति? वस्तुतः स्वसमभिव्याहृतपदे अस्ति, तस्य बोधे सहकारिणः भवन्ति निपाताः। एवं स्फोटस्यापि विषये व्यञ्जनावृत्तिः अङ्गीक्रियते। एषा व्यञ्जना कुत्र इति चेत् सर्वत्र भवति। शब्दे, अर्थे, पदे, पदैकदेशे, वर्णरचनायां, चेष्टादिषु सर्वत्र व्यञ्जना भवितुम् अर्हति। वक्त्रादिवैशिष्ट्यज्ञानं व्यङ्ग्यविशेषबोधे सहकारी। अर्थात् वक्ता, श्रोता, देशः, कालः, प्रसङ्गः इत्यादीनां ज्ञानेन विशिष्टस्य व्यङ्ग्यार्थस्य बोधः सह क्रियते, किन्तु सर्वत्र एतेषां ज्ञाने सत्येव व्यङ्ग्यार्थस्य बोधः इत्यपि नास्ति। कदाचित् एतज्ज्ञानं विनापि व्यङ्ग्यार्थः बुध्यते, कदाचित् तु वक्तृविशेषे ज्ञाते एव व्यङ्ग्यार्थस्य बोधः भवति इत्यस्ति। तार्किकमतेन लक्षणाया व्यञ्जनायाः गतार्थत्वस्य निराकरणम्। तो तार्किकानां मते लक्षणया व्यञ्जना गतार्थ, अर्थात् लक्षणावृत्त्यैव एतादृशाः अर्थाः सिद्ध्यन्ति, न तु व्यञ्जनानाम्नी पृथग्वृत्तिः अपेक्ष्यते इति तार्किकाः। तत्तु न अङ्गीक्रियते। कारणं तु पूर्वमपि उक्तं। वैलक्षण्यं लक्षणायाः व्यञ्जनायाश्च। लक्षणायां मुख्यार्थबाधः मुख्यार्थेन सम्बन्धश्च निश्चयेन अपेक्ष्यते। व्यञ्जनायां तु उभयोः अपेक्षा नास्ति। मुख्यार्थस्य बाधोऽपि न भवति, तेन सम्बन्धस्यैव अर्थस्य भानम् इत्यपि नास्ति। अतः व्यञ्जना लक्षणया न गतार्था, पृथग्वृत्तित्वेन अङ्गीकरणीया एव इति वैयाकरणानां सिद्धान्तः। सो तदग्रे स्फोटप्रकरणस्य अध्ययनमपि आरब्धं। तत्र वृत्त्याश्रयः शब्दः नाम वाचकः, अर्थवाचकः शब्दः कः इत्यत्र एकः वर्णाः प्रत्येकं वाचकाः इति चेत् द्वितीयादिवर्णानाम् उच्चारणस्य वैयर्थ्यं भवति। यदि वर्णसङ्घातः वाचकः इत्यङ्गीक्रियते तर्हि सङ्घातस्यैव असम्भवः। वर्णानाम् उच्चरितप्रध्वंसित्वात् यौगपद्यं न सम्भवति, प्रत्यक्षत्वमपि न सम्भवति, अयं पूर्वः अयं परः इत्यादि व्यवहारोऽपि न युज्यते। अतः वर्णसङ्घातः वाचकः इत्यपि न सम्भवति इति नागेशः। अग्रे स्फोटस्य विषये पश्यामः। शिवन्नत्वा हि नागेशे नानिन्द्या परमालघुः वैयाकरणसिद्धान्तमञ्जूषैषा विरच्यते।